धर्म समाज संस्कृत महाविद्यालयस्य व्याकरण विभागीयः सह प्राचार्यः डॉक्टर भगवन्नारायण मिश्रः। अहं शास्त्री प्रथम खंडे अनिवार्य प्रथम पत्रे निर्धारितः लघुसिद्धांत कौमुदी वर्तते तम अधिकृत्य बहु विकल्पीय प्रश्नोत्तराणि प्रस्तौमि। पाणिनेः मातुः नाम किम् अस्ति? बहुविकल्पाः सन्ति। दाक्षी, साक्षी, गोणिका, गोपिका। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति दाक्षी। पाणिनेः पितुः नाम किमस्ति? बहुविकल्पाः सन्ति। सलङ्कः, मयङ्कः, कैयटः, जय्यटः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति सलङ्कः। बाह्यप्रयत्नस्य कति भेदाः? बहुविकल्पाः सन्ति। एकादशधा, द्वादशधा, त्रयोदशधा, चतुर्दशधा। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति एकादशधा। केन प्रत्याहारेण हकारद्वयं गृह्यते? बहुविकल्पाः सन्ति। हल, अट, अच, यण्। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति हल प्रत्याहारः। गुणसंज्ञकः कः? बहुविकल्पाः सन्ति। ओकारः, औकारः, आकारः, ऐकारः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति ओकारः। लघुसिद्धान्तकौमुद्याः प्रणेताः कः वर्तते? बहुविकल्पाः सन्ति। वरदराजः, पाणिनिः, नागेशः, भट्टोजीदीक्षितः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति वरदराजः। कति सुपविभक्तिप्रत्ययाः सन्ति? बहुविकल्पाः सन्ति। एकविंशतिः, द्वाविंशतिः, त्रयोविंशतिः, चतुर्विंशतिः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति एकविंशतिः। शब्दः कथं पदं भवति? बहुविकल्पाः सन्ति। सुपप्रत्ययेन, कृत्यप्रत्ययेन, तद्धितप्रत्ययेन, उणादिप्रत्ययेन। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति सुपप्रत्ययेन। यकारस्य सम्प्रसारणं किमस्ति? इकारः, उकारः, ऋकारः, लृकारः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति इकारः। माहेश्वरसूत्राणाम् उत्पत्तिः कस्मात् अभूत्? बहुविकल्पाः सन्ति। डमरूतः, वीणातः, ध्वनितः, वाद्यतः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति डमरूतः। अधिपूर्वकस्था धातोः आधारवाचके शब्दे का विभक्तिः भवति? बहुविकल्पाः सन्ति। तृतीया, द्वितीया, चतुर्थी, पंचमी। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति द्वितीया। समयायोगे का विभक्तिः भवति? बहुविकल्पाः सन्ति। पंचमी, तृतीया, द्वितीया, षष्ठी। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति द्वितीया। सहयोगे का विभक्तिर्भवति? बहुविकल्पाः सन्ति। पंचमी, तृतीया, चतुर्थी, द्वितीया। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति तृतीया। अन्तस्थवर्णाः कति सन्ति? बहुविकल्पाः सन्ति। य, र, ल, व, अ, ब, स, ध,
स स स ह प फ ब भ एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति य व र ल। युस्त्राख्यौ इत्यनेन का संज्ञा भवति? घी संज्ञा, घू संज्ञा, नदी संज्ञा, प्रातिपदिक संज्ञा। इत्यनेन एतेषु बहुविकल्पेषु इत्यनेन नदी संज्ञा भवति। कः शब्दः क्रियाविशेषणम् अस्ति? तीव्रगामी, ग्रामं, रक्तं, स्थानम्। एतेषु बहुविकल्पेषु क्रियाविशेषणम् अस्ति तीव्रगामी। कृष्णसर्पः इत्यत्र कः समासः? कर्मधारयः, बहुव्रीहिः, अव्ययीभावः, प्रादितत्पुरुषः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति कर्मधारयः। मध्यपदलोपी समासस्य किमुदाहरणम् अस्ति? बहुविकल्पाः सन्ति शाक्पार्थिवः, अक्षसौण्डः, क्रियाकुशलः, अनिस्वरः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति शाक्पार्थिवः। कारकाणि कतिश भवन्ति? बहुविकल्पाः सन्ति 8, 7, खट, 5। एतेषु बहुविकल्पेषु खटकारकाणि भवन्ति। समासस्य अर्थम् अस्ति संक्षेपः, विशद, परार्थविधानं, वाक्यांशः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति संक्षेपः। प वर्णस्य उच्चारणस्थानं किमस्ति? बहुविकल्पाः सन्ति कण्ठः, तालुः, ओष्ठौ, दन्ताः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति ओष्ठौ। शक प्लस अन्धु इत्यस्य कृते सन्धौ किं रूपं भवति? शकान्धुः, शकान्धुः, शकअन्धुः, शर्क अन्धुः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति शकन्धुः। लघुसिद्धान्त कौमुदी मंगलाचरणे को देवः नमस्कृतः? बहुविकल्पाः सन्ति शुद्ध देवी, सरस्वती, गुण्या, लक्ष्मीः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति सरस्वती। समासस्य कति प्रमुख भेदाः वर्तन्ते? बहुविकल्पाः सन्ति 4, 5, खट, 7। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति 4। उपगङ्गम् इत्यत्र कः समासः? अत्र बहुविकल्पाः सन्ति तत्पुरुषः, अव्ययीभावः, केवलसमासः, द्विगुः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति अव्ययीभावः। अकथितञ्च इत्यनेन का संज्ञा विधीयते? बहुविकल्पाः सन्ति कर्मसंज्ञा, कारकसंज्ञा, गुणसंज्ञा, अकथितसंज्ञा। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति कर्मसंज्ञा। अच पदेन के गृह्यन्ते? बहुविकल्पाः सन्ति अनुनासिकवर्णाः, स्वरवर्णाः, व्यञ्जनवर्णाः, ह्रस्ववर्णाः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति स्वरवर्णाः। तत्पुरुषस्य कः उपभेदः वर्तते? बहुविकल्पाः सन्ति अव्ययीभावः, द्वन्द्वः, कर्मधारयः, बहुव्रीहिः। एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति कर्मधारयः।
गुणसंज्ञको कोऽस्ति बहुविकल्पाः सन्ति ऋकारः उकारः ओकारः औकारः एतेषु बहुविकल्पेषु शुद्धम् उत्तरं भवति ओकारः इति एवं पाठयित्वा अहं विरमामि।